Om Namah Shivaya. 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 Shivaya. ॐ गुरुभ्यो नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मत्श्रीगुरुपर्यन्तां वन्दे गुरुपरम्पराम्। अपवित्र पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यस्मरे पुण्डरीकाक्षं सहायाभ्यन्तरशुचिः आवाहनम् नारायणं पद्मभवम् वसिष्ठम् शक्तिं च तद्गोत्रपराशरम् च व्यासं शुकं गौडपदं महान्तम् गोविन्दयोगेन्द्रमदासशिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तान्वलकं च शिष्यम् तं त्रोटकं वातिककारवन्यान् अस्मद्गुरुं सन्ततमानतोऽस्मि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादम् शङ्करं लोकशङ्करम् शङ्करं शङ्कराचार्यम् केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। यद्वारे निखिलानि लिम्बपरिषत् सिद्धिं विदत्तेरीशम् श्रीमच्छ्रीरसितं जगत्
जगद्गुरुपदं नत्वात्मतृप्तिं गता लोकाज्ञानपयोदपाटनदुरं श्रीशङ्करं शर्मदं ब्रह्मानन्दसरस्वतीं गुरुवरं ध्यायामि ज्योतिर्मयम् आवाहनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः आसनं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः स्नानं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः वस्त्रं समर्पयामि श्रीगुरुचरणकमलेभ्यो चन्दनं समर्पयामि श्रीगुरुचरणकमलेभ्यो अक्षतां समर्पयामि श्रीगुरुचरणकमलेभ्यो पुष्पं समर्पयामि श्रीगुरुचरणकमलेभ्यो धूपं समर्पयामि श्रीगुरुचरणकमलेभ्यो दीपं समर्पयामि श्रीगुरुचरणकमलेभ्यो आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नैवेद्यं समर्पयामि श्रीगुरुचरणकमलेभ्यो आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो ताम्बूलं समर्पयामि श्रीगुरुचरणकमलेभ्यो श्रीफलं समर्पयामि श्रीगुरुचरणकमलेभ्यो आराधिक्यं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि आराधिक्यं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः पुष्पाञ्जलिं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः
व्याप्तदेहाकारम् व्याप्तं येन चराचरम् तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्री ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादि लक्ष्यम् एकं नित्यं विमलमचलं सर्वदी साक्षिभूतं भावातीतं त्रिगुणसहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै